अतः प्रणमामि। रिक्तः सर्वो भवति हि लघुः पूर्णता गौरवाय इयं सूक्तिः वर्तते। महाकवि कालिदास विरचित मेघदूतस्य पूर्व मेघ विभागे इयं सूक्तिः अस्ति। तत्र यक्षः मेघं प्रति कथयति, त्वया उज्जयिनीतः अग्रे यदा गमनीयं भविष्यति तदा जलं पीत्वा गन्तव्यं, त्वया जलं धारणीयं, जलेन त्वं भारपरिपूर्णो भविष्यसि, तेन पवनः त्वां यत्र कुत्रापि नानिलः सक्षति त्वाम्। अनिलः इत्युक्ते पवनः यत्र कुत्रापि भ्रामयितुं न समर्थो भविष्यति, अतः त्वं गन्तव्यस्थलं प्रति गन्तुम् अर्हः भविष्यसि इति कृत्वा त्वया रिक्तता न धार्या इति प्रसङ्गः। एनं प्रसङ्गम् अवलम्ब्य तत्र यक्षः कथयति रिक्तः सर्वो भवति हि लघुः। लघु इत्युक्ते तत्र भाररहितः लघुः, पूर्णता गौरवाय। पूर्णता, सा पूर्णता तु गौरवाय अस्ति, अतः तत्र भारभरितेन त्वया भाव्यं। किन्तु अत्र गूढार्थो अयम् अस्ति यत् मानवेनापि तत्र पूर्णेन भाव्यं, पूर्णस्तु परमात्मा एव खलु, तथापि यथाशक्यं तपसा ज्ञानेन यथा पूर्णता भवेत् तथा सदा सर्वदा प्रयत्नशीलेन एव भाव्यं, रिक्तेन न भाव्यं। यदि रिक्तः चेत् तदा लघुः भवति, समाजे हास्यमानो भवति, समाजे उपहास्यमानो भवति। अतः पूर्णतायाः यथा तत्र प्राप्तिर्भवेत्, पूर्णता अधिवाप्ता भवेत्, प्राप्ता भवेत्, तथा व्यवहर्तव्यम् इत्यस्याः मातः प्रणमामि। रिक्तः सर्वो भवति हि लघुः पूर्णता गौरवाय इयं सूक्तिः वर्तते। महाकविकालिदासविरचित मेघदूतस्य पूर्व मेघ विभागे इयं सूक्तिः अस्ति। तत्र यक्षः मेघं प्रति कथयति, त्वया